महागणपतये नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यव उतो इषभे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः। यात इषुः शिवतमा शिवम् बभोवते धनुः। शिवा शरव्या यातभतया नो रुद्रमृडया। याते रुद्रशिवा तनोरघोरापापकाशिनी। अयानस्तनुभाषन्दमया गिरिशन्ताभिजागशीः। यामिषम् गिरिशन्तहस्ते बिभर्ष्यस्तवे। शिवाङ्गिरित्रताङ्कुरमाहिगुंसेः पुरुषम् जगत्। शिवेन वचसा त्वा गिरिशाच्छावदामसि। तथा नः सर्वमिज्जगदयक्ष्मगो समना असत्। अध्यवाजदधिभक्ता प्रथमो देव्याभिषक्। अहेगश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः। असौ यस्ताम्र अरुण उत बभ्रः सुमङ्गलः। ये चेमागं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैशाखं हेळ ईमहे। असौ यो वसत्पतिनेरग्रीवो विलोहितः। उतैनं गोपा अदृशन्नदृशन्नदहार्यः। उतैनं विश्वा भूतानि स दृष्टो मृडयातिनः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे। अथो ये अस्य सत्त्वानो हन्तेभ्यो करं नमः। प्रमुञ्च धन्वनस्त्वमुभयोरात्मियोर्जाम्। याश्च ते हस्त इषवः पराता भगवोऽवप। अवतत्यधनस्त्वगं सहस्राक्षशते शुधे। निशीर्यशल्यानाम् मुखा शिवानः सुमना भव। विद्यन्धनः कपर्दिना विशल्या बाणवागुम् उत। अनेशन्नस्येषव आहुरस्य निषङ्गतिः। याते हेतुम् मेढष्टमहस्ते बभोवते धनुः। तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा। नमस्ते अस्त्वायुधायानादताय धृष्णवे। उभाभ्यामुदते नमो बाहुभ्याम् तव धन्वने। परिते धन्वनो हेतुरस्मान् वृणक्तु विश्वतः। अथो य इषधस्तभारे अस्मन्निधेहितम्। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्धकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यबाहवे सेनान्ये दिशाम् च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनाम् पतये नमो नमः। सत्पिञ्जराय त्विषीमते पथीनाम् पतये नमो नमो बभ्रशाय विव्याधनेन्नानाम् पतये नमो नमः। हरिकेशायोपवीतिने पुष्टानाम् पतये नमो नमो भवश्च हेत्यै जगताम् पतये नमो नमः। रुद्रायातताविने क्षेत्राणाम् पतये नमो नमः। स्तोतायाहन्ताय वनानाम् पतये नमो नमः। रोहिताय स्थपतये वृक्षाणाम् पतये नमो नमो मन्त्रिणे वाणजाय कक्षाणाम् पतये नमो नमः। भवन्तये वारिवस्कृतायोषधीनाम् पतये नमो नमः। उच्चेभ्यो शायाक्रन्दयते पत्नीनाम् पतये नमो नमः। नवीताय धावते सत्त्वनाम् पतये नमः। नमः सहमानाय निव्याधिन आव्याधिनीनाम् पतये नमो नमः। ककुभाय निषङ्गिणे स्तेनानाम् पतये नमो नमः। निषङ्गिण इषुधमते तस्कराणाम् पतये नमो नमो। वञ्चते परिवञ्चते स्तायोनाम् पतये नमो नमः। विचेरवे परिचरायारण्यानाम् पतये नमो नमः। स्पृधाविभ्यो जिघागं सद्भ्योमुष्णताम् पतये नमो नमः। अतिमभ्यो नक्तञ्चलभ्यः प्रकृन्तानाम् पतये नमो नमः। उष्णीषणे गिरिजराय कुलञ्जानाम् पतये नमो नमः।